श्री महालक्ष्म्याष्टक स्तोत्र या स्तोत्राचं पठण केलं असता राज्यप्राप्ती तसंच दररोज एक वेळ पठण केले असता महापाप नाश पावतात दिवसा दोन वेळेला पठण केले असता धनधान्याची समृद्धी होते आणि त्रिकाल पठण केलं असता शरीरस्थ षड्रिपूंची निवृत्ती होऊन आध्यात्मिक प्रगती होते नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिनमोऽस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मिनमोऽस्तु ते सर्वज्ञे सर्ववरधे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी देवि महालक्ष्मिनमोऽस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमुहूर्ते सदा देवी महालक्ष्मिनमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजे योगसम्भूते महालक्ष्मिनमोऽस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवि महालक्ष्मिनमोऽस्तु ते पदमासनस्थिते देवी परब्रह्मस्वरूपिणि परमेशि जगन्मातर् महालक्ष्मिनमोऽस्तु ते श्वेताम्बरधरे देवी नालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मिनमोऽस्तु ते, ते जगन्मातर, महालक्ष्म्यष्टकस्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन्नित्यं महापापविनाशनम् द्विकालैः नित्यं धनधान्यसमन्वितः त्रिकालैः नित्यं, धन नित्यं। महाशत्रुविनाशनम् महालक्ष्मीर्भवेन्नित्यम् प्रसन्ना वरदाशुभा ओ